विष्णुरेव च योगस्य करणं चैव सर्वविष्णुमयं जगत् विष्णुर्विष्णुर्विष्णु श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणो द्वितीयपरार्धे श्रीश्वेतवाराकल्पे सप्तमे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलिप्रथमचरणे भूलोके भारतवर्षे भरतखण्डे जम्बूद्वीपे आर्यावर्तान्तर्गत ब्रह्मावर्तैकदेशे गोदावर्या पश्चिमदिग्विभागे अस्मिन् कच्छप्रदेशे नारायणसरोवर कोटेश्वर तीर्थान्तर्गत अंजारूपमण्डलान्तर्गत जवाहरनगर मध्ये तथा च देव ब्राह्मणानां सन्निधौ षड्चत्वारिंशदुत्तरैकोनविंशतितमे श्रीशालिवाहनशके अशीति अधिकदिवे सहस्राब्दे विक्रम वर्षे क्रोधिनाम संवत्सरे मासानामुत्तमे भाद्रपदमासे शुक्लपक्षे सप्तम्यायां तिथौ अनुराधा नक्षत्रे विष्कुम्भयोगे गर्जैवं मणिजकर्णे भौमवासरे वृश्चिकस्थचन्द्रः सिंहस्थसूर्यः वृषभस्थबृहस्पतिदेवगुरौ अष्टम्यायां तिथौ ज्येष्ठा नक्षत्रे प्रीतियोगे विष्णुदेवं भावकर्णे सौम्यवासरे वृश्चिकस्थचन्द्रः धनस्थसूर्यः सिंहस्थबृहस्पतिदेवं वृषभस्थबृहस्पतिदेवगुरौ शरदऋतौ दक्षिणायनेवं ग्रहगुणगणविशेषेण विशिष्टायां शुभपुण्यतिथौ गोत्रोच्चारः આપણા ગોત્રનો ખ્યાલ હોય તો ઉચ્ચાર કરવાનો ગોત્ર એટલે આપણી એક ઋષિ પરંપરા છે સાહેબ કે આપણે કયા ઋષિના સંતાનો છીએ એ ઋષિ પરંપરાથી ચાલી આવતી જેને